विराट पर्वणि विराट पर्वणि यथाशक्ति यथाशक्ति एकविंशाध्याय एकविंशाध्याय अंतर्गत अंतर्गत श्लोकपारायणम् श्लोकपारायणम् श्री आदित्य स्तोत्र श्री आदित्य स्तोत्र पारायणं च पारायणं च आचार्य मुखेन आचार्य मुखेन करिष्यामहे करिष्यामहे श्रीकृष्ण ध्यानम् श्रीकृष्ण ध्यानम् अतसी पुष्प संकाशम् अतसी पुष्प संकाशम् हारनूपुर शोभितम् हारनूपुर शोभितम् रत्न कंकण केयूरम् रत्न कंकण केयूरम् कृष्णं वंदे जगद्गुरुम् कृष्णं वंदे जगद्गुरुम् देवी ध्यानम् देवी ध्यानम् या देवी सर्वभूतेषु या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता बुद्धिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः नमस्तस्यै नमो नमः व्यासध्यानम् व्यासध्यानम् व्यासाय विष्णुरूपाय व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः वासिष्ठाय नमो नमः अथ विराट पर्वणि एकविंशोऽध्यायः एकविंशोऽध्यायः भीमसेन उवाच भीमसेन उवाच शृणु भद्रे शृणु भद्रे परारोहे परारोहे क्रोधात् तत्र तु चिन्तितम् चिन्तितम् त्वां वै सभागताम् सभागताम् दृष्ट्वा दृष्ट्वा मात्स्यानाम् मात्स्यानाम् कदनम् महत् कदनम् महत् कर्तुकामेन कर्तुकामेन भद्रन्ते भद्रन्ते वृक्षश्चावेक्षितो वृक्षश्चावेक्षितो मया मया तत्र माम् धर्मराजस्तु धर्मराजस्तु कटाक्षेण कटाक्षेण न्यवारयत् न्यवारयत् तं ध्यात्वा तं ध्यात्वा वाङ्मुखः वाङ्मुखः तूष्णीं तूष्णीं आस्थितोऽस्मि आस्थितोऽस्मि महानसे महानसे वैशम्पायन उवाच वैशम्पायन उवाच आश्वासयन् हि आश्वासयन् हि पाञ्चालीं पाञ्चालीं भीमसेन भीमसेन उवाचः उवाचः भीम उवाच भीम उवाच धिगस्तु मे धिगस्तु मे बाहुबलम् बाहुबलम् गाण्डीवम् गाण्डीवम् फाल्गुणस्य च फाल्गुणस्य च यत्ते रक्तौ यत्ते रक्तौ पुरा भूत्वा पुरा भूत्वा पाणी पाणी कृतकिणा विमौ कृतकिणा विमौ सभायान्तु सभायान्तु विराटस्य विराटस्य करोमि करोमि कदनं महत् कदनं महत् तत्र मे तत्र मे कारणं भाति कारणं भाति कौन्तेयो कौन्तेयो यत्प्रतीक्षते यत्प्रतीक्षते अथवा अथवा कीचकस्याहं कीचकस्याहं बोधयामि बोधयामि पदाशिरः पदाशिरः ऐश्वर्य ऐश्वर्य मदमत्तस्य मदमत्तस्य क्रीडन्निव क्रीडन्निव महाद्विपः महाद्विपः अथ
आदित्यस्तोत्रम् अथ आदित्यस्तोत्रम् युधिष्ठिर उवाच युधिष्ठिर उवाच त्वं भानो जगतश्चक्षुः त्वं भानो जगतश्चक्षुः त्वमात्मा सर्वदेहिनां त्वमात्मा सर्वदेहिनां त्वं योनिः सर्वभूतानां त्वं योनिः सर्वभूतानां त्वमाचारः क्रियावताम् त्वमाचारः क्रियावताम् त्वं गतिः सर्वसांख्यानां त्वं गतिः सर्वसांख्यानां योगिनां त्वं परायणम् योगिनां त्वं परायणम् अनावृतार्गलद्वारम् अनावृतार्गलद्वारम् त्वं गतिस्त्वं मुमुक्षताम् त्वं गतिस्त्वं मुमुक्षताम् त्वया सन्धार्यते लोकः त्वया सन्धार्यते लोकः त्वया लोकः प्रकाश्यते त्वया लोकः प्रकाश्यते त्वया पवित्रीक्रियते त्वया पवित्रीक्रियते निर्व्याजं पाल्यते त्वया निर्व्याजं पाल्यते त्वया त्वामुपस्थाय काले तु त्वामुपस्थाय काले तु ब्राह्मणा वेदपारगाः ब्राह्मणा वेदपारगाः स्वशाखा विहितैर्मन्त्रैः स्वशाखा विहितैर्मन्त्रैः अर्चिन्तृषिगणार्चितम् अर्चन्तृषिगणार्चितम् तव दिव्यं रथं यान्तम् अनुयान्ति वरार्थिनः अनुयान्ति वरार्थिनः सिद्धचारणगन्धर्वाः सिद्धचारणगन्धर्वाः यक्षगुह्यकपन्नगाः यक्षगुह्यकपन्नगाः त्रयस्त्रिंशच्च वैदेवाः त्रयस्त्रिंशच्च वैदेवाः तथा वैमानिकागणाः तथा वैमानिकागणाः सोपेन्द्राः समहेन्द्राश्च सोपेन्द्राः समहेन्द्राश्च त्वामिष्ट्वा सिद्धिमागताः त्वामिष्ट्वा सिद्धिमागताः उपयान्त्यर्चयित्वा तु उपयान्त्यर्चयित्वा तु त्वां वै प्राप्तमनोरथाः त्वां वै प्राप्तमनोरथाः दिव्यमन्दारमालाभिः दिव्यमन्दारमालाभिः तूर्णं विद्याधरोत्तमाः तूर्णं विद्याधरोत्तमाः गुह्याः पितृगणाः सप्त गुह्याः पितृगणाः सप्त ये दिव्या ये च मानुषाः ये दिव्या ये च मानुषाः ते पूजयित्वा त्वामेव ते पूजयित्वा त्वामेव गच्छन्त्याशु प्रधानताम् गच्छन्त्याशु प्रधानताम् वसवो मरुतो रुद्राः वसवो मरुतो रुद्राः ये च साध्या मरीचिपाः ये च साध्या मरीचिपाः बालखिल्यादयः सिद्धाः बालखिल्यादयः सिद्धाः श्रेष्ठत्वं प्राणिनां गताः श्रेष्ठत्वं प्राणिनां गताः सब्रह्मकेषु लोकेषु सब्रह्मकेषु लोकेषु सप्तस्वप्यखिलेषु च सप्तस्वप्यखिलेषु च न तद्भूतमहं मन्ये न तद्भूतमहं मन्ये यदर्कादतिरिच्यते यदर्कादतिरिच्यते सन्ति चान्यानि सत्त्वानि सन्ति चान्यानि सत्त्वानि वीर्यवन्ति महान्ति च वीर्यवन्ति महान्ति च न तु तेषां तथा दीप्तिः न तु तेषां तथा दीप्तिः प्रभावो वा यथा तव प्रभावो वा यथा तव ज्योतींषि त्वयि सर्वाणि ज्योतींषि त्वयि सर्वाणि त्वं सर्वज्योतिषां पतिः त्वं सर्वज्योतिषां पतिः त्वयि सत्यं च सत्त्वं च त्वयि सत्यं च सत्त्वं च सर्वे भावाश्च सात्विकाः सर्वे भावाः
भावस्य सात्विकाः त्वत्तेजसा कृतं चक्रम् त्वत्तेजसा कृतं चक्रम् सुनाभं विश्वकर्मणा सुनाभं विश्वकर्मणा देवारीणां मदो येन देवारीणां मदो येन नाशितः शार्ङ्गधन्वना नाशितः शार्ङ्गधन्वना त्वमादायां शुभिस्तेजः त्वमादायां शुभिस्तेजः निदाघे सर्वदेहिनां निदाघे सर्वदेहिनां सर्वौषधिरसानाञ्च सर्वौषधिरसानाञ्च पुनर्वर्षासु मुञ्चसि पुनर्वर्षासु मुञ्चसि तपन्त्यन्ये दहन्त्यन्ये दहन्त्यन्ये गर्जन्त्यन्ये तथा घनाः गर्जन्त्यन्ये तथा घनाः विद्योतन्ते प्रवर्षन्ति विद्योतन्ते प्रवर्षन्ति तव प्रावृषिरश्मयः तव प्रावृषिरश्मयः न तथा सुखयत्यग्निः न तथा सुखयत्यग्निः न प्रावारा न कम्बलाः न प्रावारा न कम्बलाः शीतवातार्दितं लोकम् शीतवातार्दितं लोकम् यथा तव मरीचयः यथा तव मरीचयः त्रयोदशद्वीपवतीं त्रयोदशद्वीपवतीं गोभिर्भासयसे महीं गोभिर्भासयसे महीं त्रयाणामपि लोकानां त्रयाणामपि लोकानां हितायैकः प्रवर्तसे हितायैकः प्रवर्तसे तव यद्युदयो न स्यात् तव यद्युदयो न स्यात् अन्धं जगदिदं भवेत् अन्धं जगदिदं भवेत् न च धर्मार्थकामेषु न च धर्मार्थकामेषु प्रवर्तेरन्मनीषणः प्रवर्ते आधानपशुबन्धेष्टि ब्रह्मक्षत्रविषाङ्गणैः ब्रह्मक्षत्रविषाङ्गणैः यदहर्ब्रह्मणः प्रोक्तम् यदहर्ब्रह्मणः प्रोक्तम् सहस्रयुगसंमितम् सहस्रयुगसंमितम् तस्य त्वमादिरन्तश्च तस्य त्वमादिरन्तश्च कालज्ञैः परिकीर्तितः कालज्ञैः परिकीर्तितः मनूनां मनुपुत्राणां मनूनां मनुपुत्राणां जगतो मानवस्य च जगतो मानवस्य च मन्वन्तराणां सर्वेषां मन्वन्तराणां सर्वेषां ईश्वराणां त्वमीश्वरः ईश्वराणां त्वमीश्वरः संहारकाले सम्प्राप्ते संहारकाले सम्प्राप्ते तव क्रोधविनिःसृतः तव क्रोधविनिःसृतः संवर्तकाग्निस्त्रैलोक्यम् संवर्तकाग्निस्त्रैलोक्यम् भस्मीकृत्यावतिष्ठते भस्मीकृत्यावतिष्ठते त्वद्दीधिति समुत्पन्नाः त्वद्दीधिति समुत्पन्नाः नानावर्णा महाघनाः नानावर्णा महाघनाः सैरावतासा शनयः सैरावतासा शनयः कुर्वन्त्याभूत संप्लवम् कुर्वन्त्याभूतसंप्लवम् कृत्वा द्वादशधात्मानम् कृत्वा द्वादशधात्मानम् द्वादशादित्यताङ्गतः द्वादशादित्यताङ्गतः संहृत्यैकार्णवम् सर्वम् संहृत्यैकार्णवम् सर्वम् त्वं शोषयसि रश्मिभिः त्वं शोषयसि रश्मिभिः त्वामिन्द्रमाहुस्त्वं रुद्रः त्वामिन्द्रमाहुस्त्वं रुद्रः त्वं विष्णुस्त्वं प्रजापतिः त्वं विष्णुस्त्वं प्रजापतिः त्वमग्निस्त्वं मनः सूक्ष्मम् त्वमग्निस्त्वं मनः सूक्ष्मम् प्रभुस्त्वं ब्रह्म शाश्वतम् प्रभुस्त्वं ब्रह्म शाश्वतम् त्वं हंसः सविता भानुः त्वं हंसः सविता भानुः अंशुमाली वृषा कपिः अंशुमाली वृषा कपिः विवस्वान्मिहिरः पूषा विवस्वान्मिहिरः पूषा मित्रो धर्मस्तथैव च मित्रो धर्मस्तथैव च सहस्ररश्मिरादित्यः
सूर्यः सहस्ररश्मिरादित्यः तपनस्त्वं गवां पतिः तपनस्त्वं गवां पतिः मार्तण्डोर्को रविः सूर्यः मार्तण्डोर्को रविः सूर्यः शरण्यो दिनकृत् तथा शरण्यो दिनकृत् तथा दिवाकरः सप्त सप्तिः दिवाकरः सप्त सप्तिः धामकेशी विरोचनः धामकेशी विरोचनः आशुगामी तमोघ्नश्च आशुगामी तमोघ्नश्च हरिताश्वश्च कीर्त्यसे हरिताश्वश्च कीर्त्यसे सप्तम्यामथ वा षष्ठ्याम् सप्तम्यामथ वा षष्ठ्याम् भक्त्या पूजां करोति यः भक्त्या पूजां करोति यः अनिर्विण्णो अनहङ्कारी अनिर्विण्णो अनहङ्कारी तं लक्ष्मीर्भजते नरम् तं लक्ष्मीर्भजते नरम् न तेषामापदः सन्ति न तेषामापदः सन्ति नाथयो व्याधयस्तथा नाथयो व्याधयस्तथा एतवानन्यमनसः एतवानन्यमनसः कुर्वन्त्यर्चनवन्दनम् कुर्वन्त्यर्चनवन्दनम् सर्वरोगैर्विरहिताः सर्वरोगैर्विरहिताः सर्वपापविवर्जिताः सर्वपापविवर्जिताः त्वद्भावभक्ताः सुखिनो त्वद्भावभक्ताः सुखिनो भवन्ति चिरजीविनः भवन्ति चिरजीविनः त्वं ममापन्नकामस्य त्वं ममापन्नकामस्य सर्वातिथ्यं चिकीर्षतः सर्वातिथ्यं चिकीर्षतः अन्नमन्नपते दातुम् अन्नमन्नपते दातुम् अभितश्रद्धयार्हसि अभितश्रद्धयार्हसि ये च तेऽनुचराः सर्वे ये च तेऽनुचराः सर्वे पादोपान्तं समाश्रिताः पादोपान्तं समाश्रिताः माठरारुणदण्डाद्याः माठरारुणदण्डाद्याः तांस्तान् वन्दे शनिक्षुभान् तांस्तान् वन्दे शनिक्षुभान् शुभया सहिता मैत्री शुभया सहिता मैत्री याश्चान्या भूतमातरः याश्चान्या भूतमातरः ताश्च सर्वा नमस्यामि ताश्च सर्वा नमस्यामि पातुं मां शरणागतम् पातुं मां शरणागतम् इति श्रीमन्महाभारते श्रीमन्महाभारते अरण्यपर्वणि अरण्यपर्वणि आदित्यस्तोत्रम् आदित्यस्तोत्रम् सम्पूर्णं सम्पूर्णम् श्रीनिवासा गोविंदा श्रीवेंकटेशा गोविंदा भक्तवत्सला गोविंदा भागवत प्रिय गोविंदा नित्य निर्मला गोविंदा नीलमेघ श्यामा गोविंदा पुराण पुरुषा गोविंदा पुंडरीकाक्षा गोविंदा नंदनंदना गोविंदा नवनीत चोरा गोविंदा पशुपालक श्री गोविंदा पाप विमोचन गोविंदा दुष्ट संहारा गोविंदा दुरित निवारण गोविंदा दुष्ट परिपालक गोविंदा कष्ट निवारण गोविंदा गोविंदा हरि गोविंदा गोकुल नंदन गोविंदा गोविंदा हरि गोविंदा गोकुल नंदन गोविंदा वराहमूर्ति गोविंदा गोपी जनलोल गोविंदा गोवर्धनोधर गोविंदा दशरथ नंदन गोविंदा दशमुख मर्दन गोविंदा
పక్షి వాహనా గోవింద పాండవ ప్రియనే గోవింద మత్స్యాకూర్మ గోవింద మధుసూదన హరి గోవింద వరాహ నరసింహ గోవింద వామన భృగురామ గోవింద బలరామానుజ గోవింద బౌద్ధ కల్గిధర గోవింద వేణువాన ప్రియ గోవింద వెంకట రమణ గోవింద గోవింద హరి గోవింద గోకుల నందన గోవింద గోవింద హరి గోవింద గోకుల నందన గోవింద సీతానాయక గోవింద శ్రిత పరిపాలక గోవింద దరిద్రజన పోషక గోవింద ధర్మ సంస్థాపక గోవింద అనాథ రక్షక గోవింద ఆపద్బాంధవ గోవింద గోవింద కరుణాసాగర గోవింద కమల దళాక్ష గోవింద కామిత ఫలద గోవింద పాప వినాశక గోవింద పాహి మురారే గోవింద శ్రీముద్రాంకిత గోవింద శ్రీవత్సాంకిత గోవింద ధరణీ నాయక గోవింద దినకర తేజ గోవింద గోవింద హరి గోవింద గోకుల నందన గోవింద గోవింద హరి గోవింద గోకుల నందన గోవింద పద్మావతి ప్రియ గోవింద ప్రసన్నమూర్తి గోవింద అభయహస్త గోవింద అక్షయ వరద గోవింద శంఖ చక్రధర గోవింద సాంగ గదాధర గోవింద విరగాదిరస్త గోవింద విరోధి మర్దన గోవింద సలగ్రమాధర గోవింద సహస్రనామ గోవింద లక్ష్మీవల్లభ గోవింద లక్ష్మణాగ్రజ గోవింద కస్తూరి తిలక గోవింద కాంచనాంబర గోవింద గరుడ వాహన గోవింద గజరాజ రక్షక గోవింద గోవింద హరి గోవింద గోకుల నందన గోవింద గోవింద హరి గోవింద గోకుల నందన గోవింద సేవిత గోవింద భారతి వందన గోవింద సప్తగిరీశ గోవింద ఏకస్వరూప గోవింద శ్రీరామకృష్ణ గోవింద రఘుకుల నందన గోవింద ప్రత్యక్ష దేవా గోవింద పరమదయాకర గోవింద వజ్ర కవచధర గోవింద వైజయంతిమాల గోవింద పట్టికాసులవాడ గోవింద వసుదేవతనయ గోవింద బిల్వప్రచారిత గోవింద భిక్షుత సంసుత గోవింద శ్రీపుంరూప గోవింద శివ కేశవమూర్తి గోవింద గోవింద హరి గోవింద గోకుల నందన గోవింద గోవింద హరి గోవింద గోకుల నందన గోవింద బ్రహ్మాండ రూప గోవింద భక్త రక్షక గోవింద నిత్య కళ్యాణ గోవింద వీరజనామ గోవింద అధిరామ ప్రియ గోవింద హరి సర్వోత్తమ గోవింద జనార్దమూర్తి గోవింద జగ సాక్షి రూప గోవింద అభిషేక ప్రియ గోవింద ఆపరివారణ గోవింద రత్న కిరీట గోవింద రామానుజనుత గోవింద స్వయం ప్రకాశ గోవింద ఆశ్రిత పక్ష గోవింద నిత్య శుభప్రద గోవింద నిఖిలలోలకేశ గోవింద గోవింద హరి గోవింద గోకుల నందన గోవింద గోవింద హరి గోవింద
ವರದಾಯಕ ಗೋವಿಂದ ವಿವರದ ರಕ್ಷಕ ಗೋವಿಂದ ಪರಮ ದಯಾಳೋ ಗೋವಿಂದ ಪದ್ಮನಾಭ ಹರಿ ಗೋವಿಂದ ತಿರುಮಲ ವಾಸ ಗೋವಿಂದ ತುಳಸೀವನಮಲ ಗೋವಿಂದ ಶೇಷಸಾಯಿನಿ ಗೋವಿಂದ ಶೇಷಾದ್ರಿಯ ಗೋವಿಂದ ಮತ್ಸ್ಯಾವತಾರ ಗೋವಿಂದ ಏಡುಮಲದ ವಾಡ ಗೋವಿಂದ ಗೋವಿಂದ ಹರಿ ಗೋವಿಂದ ಗೋಕುಲ ನಂದನ ಗೋವಿಂದ ಗೋವಿಂದ ಹರಿ ಗೋವಿಂದ ಗೋಕುಲನಂದನ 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 ಗೋವಿಂದ ಗೋಕುಲನಂದನ ಗೋವಿಂದ ಗೋಕುಲನಂದನ ಗೋವಿಂದ ಗೋಕುಲನಂದನ ಗೋವಿಂದ ಏಡುಗುಂಡಲವಾಡ ವೆಂಕಟರಮಣ ಗೋವಿಂದ ಗೋವಿಂದ ಅಪತ್ ಬಂಧವ ಅನಾಥ ರಕ್ಷಕ ಗೋವಿಂದ ಗೋವಿಂದ ಅಥ ನವಗ್ರಹ ಪ್ರಾರ್ಥನಾ ಅಥ ನವಗ್ರಹ ಪ್ರಾರ್ಥನಾ ಆದಿತ್ಯಾಯ ಚ ಸೋಮಾಯ ಆದಿತ್ಯಾಯ ಚ ಸೋಮಾಯ ಮಂಗಳಾಯ ಬುಧಾಯ ಚ ಮಂಗಳಾಯ ಬುಧಾಯ ಚ ಗುರು ಶುಕ್ರ ಶನಿಭ್ಯಶ್ಚ ಗುರು ಶುಕ್ರ ಶನಿಭ್ಯಶ್ಚ ರಾಹವೇ ಕೇತವೇ ನಮಃ ರಾಹವೇ ಕೇತವೇ ನಮಃ ಅಥ ಕ್ಷಮಾ ಪ್ರಾರ್ಥನಾ ಅಥ ಕ್ಷಮಾ ಪ್ರಾರ್ಥನಾ ಯದಕ್ಷರ ಪದ ಭ್ರಷ್ಟಂ ಯದಕ್ಷರ ಪದ ಭ್ರಷ್ಟಂ ಮಾತ್ರಾಹೀನಂಚ ಯದ್ ಭವೇತ್ ತತ್ಸರ್ವಂ ಕ್ಷಮ್ಯತಾಂ ದೇವ ತತ್ಸರ್ವಂ ಕ್ಷಮ್ಯತಾಂ ದೇವ ನಾರಾಯಣ ನಮೋಸ್ತುತೇ ನಾರಾಯಣ ನಮೋಸ್ತುತೇ ಅಥ ಭಗವತ್ ಸಮರ್ಪಣಂ ಅಥ ಭಗವತ್ ಸಮರ್ಪಣಂ ಕಾಯೇನ ವಾಚಾ ಮನಸೇಂದ್ರಿಯೈರ್ವ ಕಾಯೇನ ವಾಚಾ ಮನಸೇಂದ್ರಿಯೈರ್ವ ಬುದ್ಧ್ಯಾತ್ಮನಾ ವಾ ಪ್ರಕೃತೇ ಸ್ವಭಾವಾತ್ ಬುದ್ಧ್ಯಾತ್ಮನಾ ವಾ ಪ್ರಕೃತೇ ಸ್ವಭಾವಾತ್ ಕರೋಮಿ ಯದ್ಯತ್ ಸಕಲಂ ಪರಸ್ಮೈ ಕರೋಮಿ ಯದ್ಯತ್ ಸಕಲಂ ಪರಸ್ಮೈ ನಾರಾಯಣಾಯೇತಿ ಸಮರ್ಪಯಾಮಿ ನಾರಾಯಣಾಯೇತಿ ಸಮರ್ಪಯಾಮಿ ಅಥ ಲೋಕಕ್ಷೇಮ ಪ್ರಾರ್ಥನಾ ಅಥ ಲೋಕಕ್ಷೇಮ ಪ್ರಾರ್ಥನಾ ಸ್ವಸ್ತಿ ಪ್ರಜಾಭ್ಯಃ ಪರಿಪಾಲಯಂತಾಂ ಸ್ವಸ್ತಿ ಪ್ರಜಾಭ್ಯಃ ಪರಿಪಾಲಯಂತಾಂ ನ್ಯಾಯೇನ ಮಾರ್ಗೇಣ ಮಹೀಂ ಮಹಿಷಾಃ ನ್ಯಾಯೇನ ಮಾರ್ಗೇಣ ಮಹೀಂ ಮಹಿಷಾಃ ಓ ಬ್ರಾಹ್ಮಣೇಭ್ಯಃ ಶುಭಮಸ್ತು ನಿತ್ಯಂ ಓ ಬ್ರಾಹ್ಮಣೇಭ್ಯಃ ಶುಭಮಸ್ತು ನಿತ್ಯಂ ಲೋಕಾಃ ಸಮಸ್ತಾಃ ಸುಖಿನೋ ಭವಂತು ಲೋಕಾಃ ಸಮಸ್ತಾಃ ಸುಖಿನೋ ಭವಂತು ಅಥ ಮಂಗಳಂ ಅಥ ಮಂಗಳಂ ಶ್ರಿಯಃ ಕಾಂತಾಯ ಶ್ರಿಯಃ ಕಾಂತಾಯ ಕಲ್ಯಾಣ ನಿಧಯೇ ಕಲ್ಯಾಣ ನಿಧಯೇ ನಿಧಯೇರ್ಥಿನಾ ನಿಧಯೇರ್ಥಿನಾ ಶ್ರೀವೇಂಕಟ ನಿವಾಸಾಯ ಶ್ರೀವೇಂಕಟ ನಿವಾಸಾಯ ಶ್ರೀನಿವಾಸಾಯ ಮಂಗಳಂ ಶ್ರೀನಿವಾಸಾಯ ಮಂಗಳಂ